ओम श्री गणेशाय नमः। अथ बालवैधव्यहर विष्णुमूर्तिदानम्। तत्प्रकारो नारदेनोक्तः। ब्राह्मणं साधुमामन्त्र्य सम्पूज्य विविधार्हणैः तस्मै दद्याद्विधानेन विष्णोर्मूर्तिं चतुर्भुजां शुद्धवर्णसुवर्णेन फलस्यैकसुलक्षणां तदर्धेन वित्तशक्त्यनुसारतः निर्मितां रुचिरां शङ्ख गदाचक्राब्जसंयुतां दधानां वाससी पीते कुमुदोत्पलमालिकां सदक्षिणां शतां दद्यान्मन्त्रमेतमुदीरयेत। प्रयोगस्तु देशकालसङ्कीर्तनान्ते मम वैधव्यारिष्टनिरसनार्थम् अखण्डसौभाग्यप्राप्तये च विष्णुप्रतिमा दानं करिष्ये। ततः ताम्रपात्रं तण्डुलेनापूर्य तदुपरि स्वर्णमयीं कृताग्न्युत्तारणप्राणप्रतिष्ठां विष्णुप्रतिमां चतुर्भुजायुधान्वितां प्रतिष्ठाप्य षोडशोपचारैः पूजयेत। पूजाकाले पीताम्बरादिवस्त्राणि कुण्डलाद्यलङ्कारान् कुङ्कुमादि पुष्पमालाश्चार्पयित्वा प्रणमेत। भगवन् कमलाकान्त सर्वमङ्गलदायक हत्वा सर्वाण्यरिष्टानि सौभाग्यं चाभिवर्धय इति सम्प्रार्थ्य ततः प्रतिगृहीतारं ब्राह्मणं सम्पूज्यार्चितप्रतिमां सोपस्करां दद्यात्। दानमन्त्रस्तु यन्मया प्राच्य जनुषी घ्नन्त्यापतिसमागमं विशोपविषशस्त्राद्यैर्हन्तो वातिसुरक्तया प्राप्यमाणं महाघोरं यशस्सौख्यधनापहम् वैधव्याद्यतिदुःखौघान्नाशय सुखलब्धये बहुसौभाग्यदात्रीं च महाविष्णुरिमां तनुं सौवर्णीं प्रतिमां शक्त्या तुभ्यं सम्प्रददे द्विज। इमां मयार्चितां विष्णुप्रतिमां सोपस्करां वैधव्यारिष्टनिरासार्थम् अखण्डसौभाग्यप्राप्तये च अमुकशर्मणे ब्राह्मणाय तुभ्यमहं सम्प्रददे इति दत्त्वा यथाशक्तिसुवर्णदक्षिणां दत्त्वा तस्मादाशिषो गृहीत्वा कन्या अनघाद्याहमस्मीति त्रिर्वदेत। एवम् अस्तु इति विप्रोक्तिं गृहीत्वा ब्राह्मणान् भोजयेत। ततो वैवाहिकं कुर्यात्। वैधव्ययोगहर विष्णुप्रतिमा दानं च इति। हरिः ओम्।